బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ డేట్కి మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. నమామి దూతం రామస్య సుఖదం చ సురద్రుపం పీనవృత్త మహాబాహుం సర్వశత్రునిబర్హణం నానారత్న సమాయుక్త కుండలాది విభూషితం సర్వదాభీష్టదాతారం సతాం వై దృఢమాహవే వాసినం చక్రతీర్థస్య దక్షిణస్థగిరౌ సదా తుంగాంబోదితరంగస్య వాతేన పరిశోభితే నానాదేశాగతై సద్భిః సేవ్యమానం నృపోత్తమైః ధూపదీపాది నైవేద్యైః పంచఖాద్యైశ్చ శక్తితః భజామి శ్రీ హనుమంతం హేమకాంతి సమప్రభం వ్యాసతీర్థయతీంద్రేణ పూజితం ప్రణిధానతః త్రివారం యః పఠే నిత్యం స్తోత్రం భక్త్యా ద్విజోత్తమః వాంఛితం లభతే భీష్టం షణ్మాసాభ్యంతరే ఖలు పుత్రార్థీ లభతే పుత్రం యశోర్థీ లభతే యశః విద్యార్థీ లభతే విద్యా ధనార్థీ లభతే ధనం సర్వధా మాస్తు సందేహో హరిస్సాక్షీ జగత్పతిః యః కరోత్యత్ర సందేహం స యాతి నిరయం ధ్రువం. లభతే విద్యా ధనార్థీ లభతే ధన.
पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम्। षण्वासाभ्यन्तरे खलु पुत्रार्थ
लभते पुत्रं यशोर्धी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम् व्यासतीर्थयतीन्द्रेण
योजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वांछितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं सयाति निरयं ध्रुवम् सद्भिः सेव्यमानं रूपोत्तमैः
धूपदीपादि नैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम् वासिनं चक्रतीर्थस्य
दक्षिणस्थगिरौ सदा तुङ्गाम्भोधि तरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम्। पीनवृत्तमहाबाहुं सर्व
शत्रुनि बर्हणम् नानारत्न समायुक्त कुंडलादि विभूषितम् सर्वदा भीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुंगांबोधि तरंगस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादि नैवेद्यैः पंचखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकांति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वांछितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं सयाति निरयं ध्रुवम्
नमामि दूतं रामस्य सुखदं च सुरद्रुवं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टम् षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनं सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम् संदेहो
जगत्पति यः करोत्यत्र संदेहं स याति निरयं ध्रुवम्। టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.